व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य विचारः प्रचलति। अद्य अंगस्य इति सूत्रस्य अवशिष्टभागस्य अथ च हलः इति सूत्रस्य विषये विचारः भवति। अद्य अंगस्य इति सूत्रविषये विचारः वर्तते। अंगस्य इति अधिकारसूत्रस्य कानि प्रयोजनानि यदर्थम् एतत् सूत्रम् उपदिष्टं वर्तते भगवता पाणिनिना। भाष्यकारः तथैव प्रश्नमपि विदधाति, कानि पुनः अंगाधिकारस्य प्रयोजनानि। तत्र अंगाधिकारस्य प्रथमं प्रयोजनम् अत्र प्रदर्श्यते। अंगाधिकारस्य प्रयोजनं संप्रसारण दीर्घत्वे इति प्रथमं प्रयोजनम् अत्र वार्तिककारेण उपन्यस्तम्। अत्र कानि पुनः अंगस्य अंगाधिकारस्य प्रयोजनानि इति प्रश्नः कथम् उत्थितः इति पूर्वं विचारणीयं वर्तते। तात्पर्यम् इत्थमस्ति, अर्थवत् ग्रहण प्रत्यय ग्रहणाभ्यां सर्वस्य इष्टस्य सिद्धिं मत्वा एतत् प्रश्नं वर्तते। अर्थवत् ग्रहण विषये प्रत्यय ग्रहण विषये अंगाधिकारस्य स्थितिः भवति, तदर्थम् अत्र प्रश्नः सञ्जातः। एतस्य प्रथमं प्रयोजनं दत्तं वर्तते संप्रसारणे दीर्घत्वे। हलः उत्तरस्य संप्रसारणस्य दीर्घः भवति। यथा हुए धातु हुए आफाने ज्या वयो हानि व्येय धातु एवं एते ये धातवः वर्तन्ते एभ्यः यदा त प्रत्ययः भवति तदा हुए त इत्यवस्थायां किति परे अत्र संप्रसारणं भवति। संप्रसारणानन्तरम् अत्र पूर्वरूपे सति अत्र हलः इति सूत्रेण अत्र दीर्घः भवति। अतएव हलः उत्तरस्य संप्रसारणस्य दीर्घत्वं यथा स्यात् तदर्थम् अत्र अंगाधिकारः कथितः वर्तते। यथा ह्वे धातोः हूतः इति रूपं, ज्या वयोः इति जीनः इति रूपं, संपूर्वक व्येय धातोः संवीतः इति रूपम्, एवं शुनः इति रूपं श्व इति धातोः। अत्र अंगाधिकारस्य उपयोगिता वर्तते संपूर्ण दीर्घार्थम्। यतो हलः इत्यत्र अंगस्य इत्यस्य अनुवृत्तिर्भवति, तेन तस्य अनुवृत्त्या अत्र अनुवृत्तस्य आवृत्त्या अंगस्य इत्यनेन हल विशेष्यते। तदा संप्रसारेण चांगम विशेष्यते, तदा तदंत विधि भवति। अर्थः जायते तत्र अंगावयवात् हलः उत्तरं यत् संप्रसारणं तदन्तस्य अंगस्य दीर्घः भवति इत्यर्थः संपद्यते। अतः अत्र अंगस्येत्यावृत्त्या अंगावयवात् हलः यदुत्तरं संप्रसारणं तदन्तस्य अंगस्य दीर्घः भवति एवं रूपेण अंगस्य आवृत्त्या एवं अंगाधिकारात् मत्वा एतस्य हलः इति सूत्रस्य अर्थः संपद्यते।
तदा अत्र एते प्रयोगाः अत्र दत्ताः सन्ति। शास्त्राभिः उक्तम् फे धातुः उक्ता प्रत्ययकृते सति संप्रसारण कार्ये वेतः हूतः इति। ज्यावयोहानो इति धातोः गृह्यति संप्रसारणे सति जीनः इति। एवं व्यय धातोः अत्र व्यय संवरणे इति धातोः अत्र वचिष्यपि यजादीनां च इति संप्रसारणे सति पूर्वरूपे च कृते अत्र दीर्घे सति वीतः इति संपूर्वकात् संवीतः इति भवति। एवमेव श्वे धातुः अत्र शूनः इति भवति। अङ्गस्य इति किम्? अत्र निरुतं दुरुतम्। अत्र निरुतम् इति निपूर्वक वेय धातुः वर्तते। वेय इति संप्रसारणं भवति। संप्रसारणे सति उतम् इति जायते। निरूपसृष्टस्य निष्ठायां संप्रसारणं भवति। अत्र किमस्ति? निरुतं दुरुतम् इत्यत्र अङ्गः, अत्र अङ्गम् इति तत्र निरुतम् इति अङ्गं नास्ति, निउ केवलम् अङ्गं वर्तते। अतः अत्र हलः उत्तरस्य संप्रसारणस्य उत्तमं भवति। अत्र अङ्गावयवस्य हलः उत्तरं संप्रसारणं नास्ति इति कृत्वा अत्र संप्रसारणं भवति। अङ्गस्य इत्यधिकारस्य महत्त्वं जायते। अपरं प्रयोजनम् अत्र दत्तं वर्तते नाम सनोर्दीर्घत्वे। नाम सनोर् इत्युक्ते नाम इति यः दीर्घः तत्र नाम इति मादाय। एवं दधि सनोति मधु सनोति इत्यत्र सनि दीर्घः भवति। तस्यापि अग्रे तत्र तात्पर्यं वर्तते। यदा अत्र नाम दीर्घः अत्र अग्निशब्दात् षष्ठी बहुवचने आम् प्रत्यये नुडागमे अग्नि नाम इंदुनाम इत्यत्र किं भवति? दीर्घः भवति। अजन्ताङ्गस्य दीर्घस्य नाम अजन्ताङ्गस्य दीर्घः भवति। यदङ्गाधिकारः न स्यात् तर्हि अत्र ग्रहणं न भवितुमर्हति इति कृत्वा अग्नीनाम इंदूनाम इत्यत्र दीर्घार्थम् अस्ति कृतं वर्तते। अङ्गस्य इति किं? कृमिणां पश्य पामनां पश्य। अत्र नाम तु वर्तते किन्तु अङ्गावयवस्य हलः परस्य तथा नास्ति इति न भवति। अत्र अङ्गावयवत्वमपि नास्ति। तत्र सनि दीर्घः भवति। चिचीषति तुष्टुषति। अत्र सनि परे दीर्घः भवति। सनि अपि दीर्घः भवति अत्र। यतोहि नाम सनो, नाम परे सन परे, सन परे दीर्घः अत्र चिचीषति। अत्र सन परे दीर्घः भवति। चीचयने धातोः चेतुमिच्छति चिचीषति, स्तोतुमिच्छति तुष्टुषति इति अत्र वर्तते। तो एवं अङ्गस्य किं? दधि सनोति मधु सनोति। अत्र षणुदाने धातुः वर्तते। तस्य रूपं भवति दधि सनोति अर्थात् दधि ददाति इत्यर्थः। अत्र अयं धातुः यः वर्तते सन धातुः, सः कथं भूतः धातुः? अनुबन्धसहिता वर्तते। सानुबन्धः अयं धातुः। तर्हि प्रत्ययोऽपि नकारे संज्ञकत्वात् सानुबन्धकः। तेन किं भवति? धातोश्च अव्यभिचारी नकारः तस्यैव अत्र ग्रहणं भवति, अन्यस्य न भवति इत्यर्थः। एवं अंगाधिकारभावे दधि सनोति इत्यादौ एव स्यात्, चिचीषति इत्यत्र न स्यात्। अतः सन इत्यस्य यद् ग्रहणं वर्तते प्रत्ययस्यैव ग्रहणं भवति, धातोर्ग्रहणं न भवति। नाम इति साश्चर्यात् इति तात्पर्यं बोध्यम्। अतएव उत्तम अर्थ वर्तते अङ्गस्य इति किं? दधि सनोति। दधि सनोति इत्युक्ते अत्र सनि परे अत्र सन घटकस्य सकारस्य अत्र न स्यात् अङ्गस्य इति कथनात्। यतोहि
अत्र सनिपरे अंगस्य दीर्घः भवति। तो सनिपरे अंगस्य दधि न भवति, यतो सनि इति धातुः। तमादाय अत्र अंगत्वं दधि इत्यत्र न भवितुमर्हति, किन्तु चिचीषत् इति भवितुमर्हति। यतो सन प्रत्ययं मत्वा अत्र अंग संज्ञा चिचि इत्यस्य तुष्टु इत्यस्य भवति। अतः दधि सनोति मधुसनो इत्यत्र कार्यं न प्रवर्तते। फलतः नाम इत्यस्य उदाहरणं भवति अग्नीनाम् इन्दूनां, सन इत्यस्य उदाहरणं भवति चीषत् तुष्टु षत् इति बोध्यम्। लिंगेत्वे इत्यप्रोक्तो लिंगिलकारे ग्लै हर्षक्षये म्लै म्लाने अत्र आत्वे सति ग्लायात् म्लायात् इत्यवस्थायाम् अत्र एत्वं भवति। तर्हि तद् एत्वम् अंगस्य भवति, अंगाभावे अत्र एत्वं न स्यात्। अतः अत्र एतत् प्रयोजनम् अत्र उक्तं वर्तते। अंगस्य इति किं? निर्ज्ञायात् निर्वायात्। अत्र हलः परः नास्ति इति कृत्वा अत्र न प्रवर्तते। निर्यायात् इत्यत्र निर्वायात् इत्यत्र। अतोभिस ऐस् त्वे अनन्तादङ्गात् परस्य भिसः ऐस् इति भवति। अतः अंगः अंगस्य इत्यधिकारः न स्यात्, तर्हि वृक्षैः पृक्षैः इति न स्यात्। अतएव अंगस्य इति किं? ब्राह्मणभिस्सा ओदनभिस्सा। अत्र भिस्सा इति शब्द भिस्सटा इति शब्द। भिस्सा इति शब्दः ओदन पर्यायवाची, भिस्सटा इति शब्दः ओदन विकारस्य वाचकः भवति इति पूर्वदिने उक्तमासीत्। किन्तु अत्र भिस् इत्युक्ते अत्र ब्राह्मण भिस्सा ओदन भिस्सटा इत्युक्ते यः भिस् इति वर्तते सः प्रत्ययः नास्ति। तं मत्वा ब्राह्मणस्य अंगत्वं नास्ति इति कृत्वा अत्र ब्राह्मण भिस्सा घटकस्य भिस् इत्यस्य ओदन भिस्सटा घटकस्य भिस् इत्यस्य ऐस आदेशः न भवति अंगात् परत्वाभावात्। लुगादिष्वडाटौ अत्र लुंग लंग लृंग शुभ दाता है। एषु अंगस्य अडागमः भवति। प्रयोजनं भवति आकाशीत् ऐहिष्ट। अत्र अंगस्य अडागमः भवति लुंग लंग लृंग शुभ दाता इति सूत्रेण। अंगत्वं क्रि इत्यत्र वर्तते, क्रि इत्येव भवति। एवं ऐहिष्ट इत्यत्र इह इति भवति। अंगस्य इति किं? प्राकरोत् अवैहिष्ट। अत्र किमस्ति? अत्र प्र इति अव्ययपदम् अव इति अव्ययपदम् अर्थात् उपसर्गपदं वर्तते। तर्हि प्राकरोत् इत्यत्र प्र इति अंगम नास्ति, अव इति अंगम नास्ति। अतः अत्र प्राकरोत् इत्यत्र अडागमः अवहिष्ट इत्यत्र आगमः न भवति, अपितु करो क्रि धातोः इह धातोः एव अडागमः भवति इति उक्तं वर्तते। अग्रे तावत् प्रयोजनमस्ति इयङ् वङ् युष्मदस्मत्तातङ्गा मीनुडा ने मुक्के ह्रस्व ई दीर्घ भित्तत्वानि। इयं उवं इति प्रयोजनं वर्तते। श्रियौ श्रियः भ्रुवौ भ्रुवः। अंगस्य इयं अंगस्य उवं भवति। अंगस्य इति किं? श्रार्थं फोर्थम अत्र अचि परे अत्र न भवति अंगत्वाभावात्। युष्मदस्मदोः प्रयोजनं साम आकम्। अत्र अंगात् युष्मदस्मात् अंगसंज्ञकात् परस्य सामः आकम् इति आदेशः। अत्र अंगस्य अभावात् न भवति, तेन युष्माकम् अस्माकम् अत्र भवति अंगात् परस्य सामः, किन्तु युष्मत् साम अस्मत् साम इत्यत्र न भवति।
युष्मत्साम अस्मत्साम इति साम शब्दः सामगुणस्य वाचकः न तु प्रत्ययस्वरूपस्य वाचकः भवति इति अत्र न प्रवर्तते अंगसंज्ञाभावात्। एवं तातंग प्रयोजनं वर्तते। जीवत जीवतात् भावान्, अत्र जीव इति अंगात् परस्य तु इत्यस्य तातंग आदेशः भवति। जीवत जीवतात् जीवतात् अंगस्य इति किमर्थं? पच हि तावत् त्वं, पच हि तावत् त्वम्। अत्र पच हि इत्यत्र पच घटकात् अकारात् परस्य हि इति वर्तते। एवं पच तु तावत् त्वम्, अत्र तु इति वर्तते। किंतु हि परे तु परे पच इति भागस्य अंगत्वाभावात् तो योस्तातंगाशिष्येन तरस्याम इति सूत्रेण पच हि तावत्त्वम् इत्यत्र यह हि वर्तते, पच तु तावत्त्वम् इत्यत्र यह तु वर्तते, तस्य स्थाने तातंग इति आदेशः न भवति। एवमेव जल्प हि तावत्त्वम् जल्प तु तावत्त्वम् इत्यत्रापि न भवति। आमिनुट प्रयोजनम्। ह्रस्व नद्यापूर्णुट ह्रस्वत्ता नद्यन्तावन्तात् चांगात् परस्यामः नुडागमः। आमिनुट प्रयोजनम्। किशोरीणां कुमारीणाम्, अत्र ञन्तमादाय ञन्तात् अंगात् परस्य आमः नुडागमः भवति। किशोरीणां कुमारीणाम्, अत्र अंगम बत्वैव भवति। अंगस्य इति किं? कुमारी आम इत्याह, किशोरी आम इत्याह, अत्रापि आम वर्तते, किन्तु तमादाय अत्र कुमारी इत्यस्य अंगसंज्ञा नास्ति इति कृत्वा अत्र नुडागमः भवति। एवं आनेनुक यजमानः पचमानः इति भवति। अंगस्य इति किं? प्राणः, अत्रापि नुडागमः वर्तते, किन्तु किम् अस्ति? अत्र तम आदाय अत्र प्र घटकस्य आकारस्य अत्र किमस्ति? प्राण इत्यत्र। प्राण इत्यत्र अन्न प्राणेन इति धातुः वर्तते प्रपूर्वक, तस्य अंगत्वं नास्ति, ततः प्रवर्तते। करे ह्रस्वः प्रयोजनं। कुमारिका किशोरिका, अत्र कुमारी किशोरी इत्यत्रापि केणः इति ह्रस्वः भवति। ककारे परे अत्र अंगस्य ह्रस्वः, अत्र अंग आधिकाराभावात् अत्र कुमारिका किशोरिका इत्यस्य सिद्धिः न स्यात्। अंगस्य इति किं? कुमारीं कायति कुमारीकः, अत्रापि यद्यपि कः शब्दः वर्तते, किन्तु तं कं शब्दम् आदाय अंगत्वं कुमारी इत्यत्र नास्ति, अतः अत्रापि न भवति। ई दीर्घः प्रयोजनम्। ई परे दीर्घः प्रयोजनं। चीयते स्तूयते, अत्र अंगस्य अत्र दीर्घः भवति। चीयते स्तु इत्यत्र अंगस्य इति किं? दधियानं मधुयानम्, अत्रापि यकारादि प्रत्ययः अस्ति, किन्तु अंगत्वं तत्र दधि मधु इत्यत्र नास्ति। कथमिति? यकारादि शब्दः वर्तते, प्रत्ययः न। कथमिति? अत्र या प्रापणे धातोः ल्युट् प्रत्यय कृते सति यानम् इति रूपं जायते। यकारस्य परत्वेपि तत्र तन्निमित्तक दधि इत्यस्य अंगत्वं नास्ति इति कृत्वा अत्रापि दीर्घप्रवृत्तिर्न भवति। भीतत्वं प्रयोजनम्। अद्भि अद्भ्यः, अत्रापि एतत् प्रयोजनं वर्तते। अत्र तकारः भवति। अद्भि अद्भ्य अत्र अपशब्दात्, अत्र न जायते अनया रीत्या। अंगस्य इति किमर्थम्? अब्भारः अब्भक्षा, अत्रापि अप वर्तते। भोग भादिः अपि भादित्वम् अपि वर्तते, किन्तु अत्र तमादाय अप शब्दस्य अंगत्वं नास्ति इति कृत्वा अत्रापि वृत्तिर्न भवति। तो एवं एतेषु प्रयोजन विशेषाः भगवता भाष्यकारेण उत्थापिताः प्रवर्तन्ते। भाष्यकारः एतेषां समीक्षणं करोति। कथयति नैतानि सन्ति प्रयोजनानि, एतानि प्रयोजनानि न भवितुम् अर्हन्ति। कथमिति? अर्थवद् ग्रहण प्रत्यय ग्रहणाभ्यां सिद्धम्। अर्थवद् ग्रहणे नानर्थकस्य ग्रहणम् इति मत्वा
अत्र किं भवति, अत्र श्रियौ श्रियः इत्यस्य सिद्धिः भवति, किन्तु श्र्यर्थं भ्वर्थम् इत्यत्र न भवति। यतो अर्थघटकः यः अकारः सः तावत् तत्र अर्थवान् नास्ति। श्रियौ इत्यत्र अच् यः वर्तते सः अर्थवान् वर्तते, औ अस् इति। एवं साम आकम इत्यत्र यह साम इति शब्दः वर्तते यस्य अर्थस्य वाचकः, तो अत्र युष्मत् साम अस्मत् साम घटकः यह साम शब्दः सः तथा अर्थवान् नास्ति, सामन शब्दः तत्र अर्थवान् वर्तते। तो एवं एतस्य सिद्धि भवति। एवमेव पच ही पचतु इत्यत्र ही इत्यस्य भिन्नः अर्थः तु इत्यस्य भिन्नः अर्थः तत्रापि एतस्य प्रवृत्तिर्न भवति। अत्र किं स्यात्, प्रत्यय प्रत्ययो प्रत्यस्य ग्रहणमिति कृत्वा ही इति अव्ययपदं तु इति अव्ययपदं न तु प्रत्ययः, अतः एतस्य ग्रहणं न भवति। एवं किशोरीणाम् इत्यत्र यः आम् वर्तते सः प्रत्ययः वर्तते, कुमारी आम् इत्यः अत्र आम् इति प्रत्ययः नास्ति। एवं यजमानः पचमानः इत्यत्रापि आन शब्दः यः वर्तते सः प्रत्ययः वर्तते, प्राणः इत्यत्र यः आन शब्दः वर्तते सः प्रत्ययः नास्ति। एवं किशोरिका कुमारिका इत्यत्रापि यः ककारः वर्तते सः प्रत्ययः वर्तते, किन्तु कुमारीं कायेत् इति कुमारीकः इत्यत्र यः क शब्दः सः प्रत्ययः नास्ति। तो एवं प्रत्ययः प्रत्ययो प्रत्ययस्य ग्रहणम् इति कृत्वा अनया परिभाषया एतेषां वारणं भवति। क्वचित् अर्थवत् ग्रहणेन अनर्थकस्य ग्रहणम् इत्येवं न भविष्यति, क्वचित् प्रत्यया प्रत्ययोः प्रत्ययस्यैव ग्रहणं भवति, अथवा प्रत्यय इति प्रकृत्यांग कार्यम् अध्येष्ये, प्रत्यये इति परतः प्रकृत्या अंग कार्यम् अध्येष्ये, अंग कार्यं भवति। यदा अंग कार्य भवति तदा अंगोद्देश्यकं कार्यं जायते। यदि प्रत्यय इति प्रकृत्या अंग कार्यम अधीशे प्राकरोत् उपैहिष्ट उपसर्गात् पूर्वम अडाटौ प्राप्नुतः तदा उच्यते अत्र न दोषः। कथमिति, सिद्धं तु प्रत्ययग्रहणीय सतादिस् तदन्तंग विधान। अत्र अंग इत्युक्ते केवलं प्रकृतेः ग्रहणं तद्विशिष्टस्य ग्रहणो न भवति। सिद्धमेतत् कथं, प्रत्ययग्रहणे यस्मात् सविहितस् तदादेः तदन्तस्य च ग्रहणं भवति। उसर्गात् पूर्वम अडाटौ न भविष्यतः अंगत्वाभावात्, अंगरहित भागस्यैव अंगसंज्ञा भवति। तत्र उसर्गस्य अंगसंज्ञा न भवितुम् अर्हति, अट्पूर्वस्यापि तत्र न भवितुम् अर्हति इत्युक्तं वर्तते। अत्र एतद्विषये एवं अत्र भाष्यकारः विचारितवान्। अत्र यत् कथनं वर्तते भाष्यकारस्य, यत् सिद्धं तु प्रत्ययग्रहणीयवशात् तदादि तदन्त विज्ञानात् इति भाष्यग्रन्थम् आदाय अत्र कैयटः किञ्चित् व्याख्याति। कथयति यत्र प्रत्ययः निमित्तत्वेन उपादीयते तत्र पूर्वं कार्यत्वेन गृह्यमाणः यस्मात् स विहितः तदादिः तत्र गृह्यते। एतच्च अंगसंज्ञा सूत्रे योग विभागत्वेन एतस्य विषये प्रतिपादितमस्ति। यत्र तु प्रत्ययः एव कार्यत्वेन आश्रियते तत्र तदन्त ग्रहणं भवति। एवं एते द्वे परिभाषे स्तः। अर्थग्रहणे नानर्थकस्य क्षम्यताम्, अर्थग्रहणे नानर्थकस्य ग्रहणम् अथ च प्रत्ययाप्रत्यययोः प्रत्ययस्य ग्रहणम् एवं रूपेण अत्र इमे द्वे परिभाषे गृह्येते। अंगाधिकार प्रत्याख्यानाय प्रत्याधिकार क्रियमाणे न किंचित प्रयोजनं दृश्यते, अतः अंगाधिकारस्य खण्डनं न भवति। अतो भिषयस् इत्यादिषु विभिन्न विभक्तिकत्वात् भिस्सा सटा इत्यादि दोषः न भवति।
विषादीनां प्रत्ययेन सम्बन्धः दुरुक्पादः। हलः इति सम्प्रसारण दीर्घत्वं च निरुतं दुरुतम् इत्यत्रापि न भवति तत्विषये पूर्वं प्रतिपादितम् आसीत्। तो एवं अंगस्य इति सूत्र विषये भूयान् विचारः भगवता भाष्यकारेण विहितः। अग्रे तावत् सूत्रं वर्तते हलः इति सूत्रम्। यद्यपि तत्र हलः इति सूत्रं वर्तते, द्वितीयं सूत्रं तदस्ति अंगावयवात् हलः यदुत्तरं सम्प्रसारणं तदन्तस्य अंगस्य दीर्घः भवति इति एतत् सूत्रस्य अर्थः। अंगावयवात् हलः यत् उत्तरं सम्प्रसारणं तदन्तस्य अंगस्य, तदन्तस्य सम्प्रसारणान्तस्य अंगस्य दीर्घः भवति। यथा ह्वे इति धातुः तस्मात् ता प्रत्ययः यत्वा तत्र सम्प्रसारणं भवति, तेन हू सम्प्रसारणे पूर्वरूपे कृते हूतो इत्यवस्था भवति। अत्र एतत् सूत्रं प्रवर्तते हलः इति। अंगः भवति हू इति, अंगावयवः हल भवति हकारः, तस्मात् उत्तरं सम्प्रसारणम् उ इति। तदन्तम् अंगं भवति हू इति, तदन्तस्य अंगस्य दीर्घः भवति। कस्य दीर्घः स्यात्? सम्पूर्ण संगस्य प्राप्तः अलुन्त्यस्य इति अन्त्यस्य उकारस्य भवति, तेन हूतः। एवमेव जीनः संवीतः एतेषां सिद्धिर् भवति। हलः इति किम्? उतः। वे इति धातोः यदा क्ता प्रत्ययः भवति उतः भवति। अत्र हलः परत्वं नास्ति सम्प्रसारणस्य, उतः उतवान् इति। अंगावयवादिति किं? निरुतम्। अंगावयवात् हलः उत्तरस्य सम्प्रसारणस्य दीर्घः भवति, अत्र नास्ति। तदन्तस्य इति किं? विद्धः विचितः। अत्र तदन्तम् अत्र नास्ति। यद्यपि विद्ध इति व्यध धातोः अत्र उक्ता प्रत्यय विद्ध इति भवति। एवमेव व्यच व्यक्तीकरणे धातोक्ता प्रत्यय कृते सति विचितः इति भवति। अत्रापि सम्प्रसारणं वर्तते, किन्तु एतत् सम्प्रसारणं यद् वर्तते तत् तदन्तत्वेन ग्रहणं न भवति। तस्य सम्प्रसारणस्य हलः परस्य हलस्य उत्तरं यत् सम्प्रसारणं तदन्तस्य अंगस्य भवति। एवम् अर्थे कृते सति अत्र विद्ध इत्यत्र धकारः, विचितः इत्यत्र चकारः अन्त्यः वर्तते, तस्य दीर्घः न भवितुमर्हति हल्पात्। अणि इत्येव तृतीयः, तृतीयेति वा निपातनात् अत्र दीर्घाभावः। अणः एव दीर्घः भवति। अणः भिन्नस्य अचः दीर्घः न भवति, तेन तृतीयः इत्यत्र अत्र निपातनात् वर्तते। त्र शब्दस्य रेफस्य सम्प्रसारणे पूर्वरूपे तृतीय इति भवति। ती प्रत्ययः त्रिशब्दस्य तीय प्रत्ययः, तथा निपातनात् अत्र सम्प्रसारणादिकार्यं जायते, अतः अत्र निपातनात् दीर्घाभावः भवति। अंगग्रहणम् अत्र आवर्तितव्यं, यथा पूर्वं भाष्ये उक्तमासीत् अत्रापि उच्यते तथैव हलः इति सूत्रे। अंगग्रहणम् आवर्तितव्यं कथं? हल विशेषणार्थम् अंगकार्य प्रतिपत्त्यर्थं च। एवं एतस्य सूत्रस्य विषये अत्र विचारः सञ्जातः काशिकाग्रन्थे। अधुना वयं भाष्यग्रन्थं पश्यामः। भाष्ये एतत् सूत्रे कीदृशः विचारः समागतः। भाष्यकारः कथयति, अस्तु तावत्। त्रि इति शब्दः, तस्मात् तीय प्रत्ययः भवति। त्रि तीय इत्यवस्थायां तीय प्रत्ययमादाय त्रि इत्यस्य अंगसंज्ञा भवति। तद्घटकस्य रेफस्य सम्प्रसारणे पूर्वरूपे सति तृतीय इति जायते। अत्र रेफात् क्षमतां हलः परं सम्प्रसारणं भवति रि इति, तस्य दीर्घः कथं न भवति इति प्रश्नः भवति जाते। एकस्मात् न भवति तृतीया इति उच्यते। अत्र अणप्रकरणात् ऋकारस्य अप्राप्तिः। तात्पर्यम् इदं वर्तते,
इतः पूर्वं यस्मात् हलः इति सूत्रे दीर्घस्य अनुवृत्तिर्भवति तत्सूत्रं वर्तते ढ्रलोपे पूर्वस्य दीर्घोणः। तस्मात् सूत्रात् अणः इति पदस्य अत्रापि अनुवृत्तिर्भवति। तेन हलः उत्तरस्य संप्रसारणस्य अणः दीर्घः भवति। अत्र संप्रसारणं तु अस्ति किन्तु अणरूपं संप्रसारणं नास्ति। अस्मात् धेतोः अत्र दीर्घः न भवति। अणरूप संप्रसारणं किम् इकारः उकारः एतौ एव भवतः अन्यौ न भवतः इति कृत्वा तत्र न भवति। अत्र तु ऋकारः भवति अतः अत्र दीर्घः न भवति। अतएव अत्र भाष्यकारः कथयति अणप्रकरणात् ऋकारस्य अप्राप्तिः अणप्रकारात् ऋकारस्य दीर्घत्वं न भविष्यति। अण इति वर्तते क्व प्रकृतं डलो पूर्वस्य दीर्घोण इत्यस्मात् सूत्रात् अण इत्यस्य अनुवृत्तिर्वर्तते। तद्वै इकः काशे इत्यनेन इग्रहणेन व्यवच्छिन्नं न शक्यम् अनुवर्तयितुम्। अर्थात इकः काशे इत्यस्मात् अत्र इकः इत्यस्य अनुवृत्तिर्न भवितुमर्हति। तेन इग्रहणेन व्यवच्छिन्नं न शक्यम् अनुवर्तयितुम्। इग्रहणस्य च अण अविशेषणत्वात् अणविशेषणम् इग्रहणम् अणः इकः इति भवितुमर्हति चेदुच्यते। यत् अणविशेषणम् इग्रहणम् अत्र स्यात् अणः इकः दीर्घः भवति इति भवितुमर्हति। तो अणरूपस्य इकः अणरूपः इक् केवलम् इकारः उकारः एव भवति अन्यः न भवति तत्र न स्यात्। प्रकाशः इत्यादौ अकारस्य दीर्घ निवृत्त्यर्थम् अत्र इका अण अत्र विशेष्यते एवं येन प्रकाशम् इत्यत्र न स्यात्। अत्र अग्रे एतद् विषये यदि तर्हि अण विशेषणम् इग्रहणं चौ दीर्घः भवति अर्थात् चकारे परे दीर्घः स्यात् इति न प्राप्नोति। अवाचा अवाचे कथं नैष उत्युच्यते नैष अणग्रहणम् अनुवर्तते। इग्रहणं निवृत्तं केवलम् अणग्रहणस्यैव अनुवृत्तिर्भवति अन्यस्य न भवति इति कृत्वा तत्र दोषः। एवमपि कर्तृचः कर्तृचा कर्तृचे अत्र न प्राप्नोति यदा अणग्रहणं क्रियते। तदा भाष्यकारः कथयति अस्तु तावत् यथा लक्षणम् अप्रयुक्ते अर्थात् तत्र दीर्घः न भवति। यत्र लक्षणस्य सूत्रस्य यत्र प्राप्तिर्भवति तत्रैव तस्य प्रवृत्तिर्जायते अतः तत्र दीर्घः न भवति इति तात्पर्यम् एतस्य जायते। अथवा उभयं निवृत्तं न तु अण् इति अनुवर्तते न तु इक् इति अनुवर्तते तर्हि प्रश्नः भवति कस्मान्न भवति तृतीय इत्यत्र दीर्घः उच्यते निपातनात्। किं निपातनम् द्वितीय तृतीय चतुर्थ्याण्यन्यत्र स्याम् इति सूत्रे सूत्रकारः द्वितीय तृतीय इति पाठं स्वीकृतवान्। द्वितीय तृतीय चतुर्थ्याण्यन्यत्र स्याम् तेन तद्रीत्या अत्र निपातनादेव अत्र दीर्घाभावः भवति इत्युक्तं वर्तते। न तु अत्र इक् पदस्य अनुवृत्तिर्भवति न तु अणपदस्य। अतः न क्वापि दोषः एव रूपेण व्यवस्थितवान् भाष्यकारः। अग्रे तावत् सूत्रं वर्तते नाम इति सूत्रम्। नाम विषये भूयान् विचारः वर्तते। एतद् विषये अत्र पूर्वं काशिकाकारः किं वर्तते तद्विषये वयं जानीमः अनन्तरं भाष्यदृष्ट्या विचारयामः। नाम इति सूत्रे अत्र काशिकाकारः व्याख्याति नाम इत्येतत् षष्ठी बहुवचनम् आगत नुट्कं गृह्यते। तात्पर्यं किमस्ति एतस्य वाक्यस्य? नाम इति सूत्रे नाम इत्यत् ग्रहणं वर्तते तत्षष्ठी बहुवचनं कथं भूतम् आगत नुट्कम् अर्थात् नुडागम विशिष्टम् अत्र गृह्यते। तस्मिन् नुडागम विशिष्टे आमि परे यः अजन्ताङ्गः
अजन्तांग यत् अजन्तांगम तस्य दीर्घः भवति। अतएव तत्र वृत्तौ अजन्तांगस्य दीर्घः स्यान्नामि इत्युक्तं वर्तते। तेन अग्नीनां वायूनां कर्तॄणां सर्वत्र भवति। अणः इत्येतत् अत्र न प्रवर्तते निवृत्तम्, अन्यथा तत्र कर्तॄणाम् इत्यस्य दीर्घः न स्यात्। आगत नुटकम ग्रहणम उत्तरार्थम उत्तर सूत्रेषु यत्र नुडागम विना कार्य सिद्धि न भवितुम् अर्हति तत्र केवलं नुडागम तत्र क्षमताम् तत्र कृते च नुटि दीर्घ प्रत्यय आगत नुटकम ग्रहणम उत्तरार्थम उत्तर सूत्रे प्रवृत्त्यर्थम तेन अत्र नुडागमस्य अनुवृत्तिर अत्र भवति नतिसि चतुर्षि इत्यत्रापि नाम इत्यादि वर्तते तदर्थम एतद् वर्तते। अन्यथा नुडेव न स्यात् इत्येवम् अत्र प्रतिपादितम्। नामि दीर्घ आमि चेत् स्यात् कृते दीर्घे न नुड् भवेत्। नामि दीर्घ नामि परे दीर्घः भवति। आमि चेत् स्यात् दीर्घः अर्थात् आमि परे दीर्घः स्यात्। तन्मत्वा अत्र कृते दीर्घे नुडागमः न स्यात्। वचनाद् यत्र तन्नास्ति नोपधायश्च चर्मणाम्। वचनाद् यत्र तन्नास्ति वचनाद् यत्र तस्य निवारणं जायते तत्र नोपधायाश्च अत्र दीर्घस्य उपधाभूतस्य निषेधः भवति चर्मणाम् इति तस्य स्वरूपं दृष्टम्। तो एवं एतस्य विषये अत्र नामी सूत्र विषये प्रतिपादितं। पश्यामः वयं भाष्ये किं लिखितं वर्तते। भाष्यकारः कथयति नाम इत्यत्र किमर्थम आमः सनकारस्य ग्रहणं गृह्यते। केवलम् आम इत्येव सूत्रमस्तु, नाम इति सूत्रं कथं वर्तते। नहि आमि न आमि दीर्घः इत्येव उच्येत। तदा उच्यते केन इदानीं सनकारस्य भविष्यति। सनकारस्य केन तत्र स्यात्। उच्यते नुड् अयम् आम भक्ता आम ग्रहणेन ग्राहिष्यते। नुड् अयम् आम भक्ता। आम भक्ता इत्युक्ते आम इति उद्दिश्य विहितः, अतः आम ग्रहणेन तस्य ग्रहणं भवति। यथा अत्र प्रतिपादयति कैयटः नुट् दीर्घयोः एक विषयत्वात् उभयानुग्रहाय पूर्व नुटि कृते अव्यवधायकत्वात् आगमानाम् अत्र दीर्घा भविष्यति अंतरेण सनकारक निर्देशं विनैव तथापि इत्येतदुक्तं वर्तते। इतरश्चोदक बुद्धि परीक्षार्थम आह केन इदानीम्। इतरश्चोदक बुद्धि परीक्षार्थम अर्थात यह प्रश्नं विदधाति तस्य बुद्धि परीक्षार्थम अत्र केन इदानीं सनकारस्य भविष्यति इत्युक्तं वर्तते। चोदकः स्वाभिप्रायमाह आम इति अर्थात अत्र आमि कृते नुडागमे कृते तत्र दीर्घः भवति इत्युक्ते केन इदानीं सनकारस्य भविष्यति। नुडि आम भक्तः आम ग्रहणेन ग्राहिष्यते। नुडि आम भक्तः आम ग्रहणेन तत्र नुडागम विशिष्टस्य प्रत्ययस्य ग्रहणं भवति। तदा तत्र दीर्घे सति अत्र रामाणां हरिणां प्रभृतयः ये प्रयोगाः ते सिद्ध्यन्ति। भाष्यकारः एतद्विषये पूर्वं वार्तिकं प्रस्तौति। श्लोकवार्तिकं नामि दीर्घे आमि चेत् स्यात् कृते दीर्घे नुड् भवात्। अर्थात नामि परे दीर्घः नामि दीर्घः अत्र नामि दीर्घः आम चेत् स्यात् अर्थात नाम परे यह दीर्घः भवति अत्र नामि इति सूत्रेण। चेत् आमि स्यात् चेत् आम परे भवेत् तर्हि दीर्घे कृते तत् नुडागमः न स्यात्। कथं ह्रस्वनद्यापो ह्रस्वन्तात् नाद्यन्तात् आवन्तात् चाङ्गात् परस्यामः नुडागमः स्यात्। ह्रस्वान्तम् अङ्गं तत्र न स्यात् अतः तत् नुडागमः न स्यात्। अतएव उत्तम वर्तते दीर्घत्वं क्रियताम् अत्र तत् अकृते दीर्घे न नुट् भवति। अग्नीनाम् अत्र नामि दीर्घे आमि चेत् स्यात् अत्र आमि चेत् स्यात् अकृते दीर्घे नुट् न स्यात्। कथं तद् दीर्घः ह्रस्वत्वाभावात् अग्नीनाम् इन्दूनाम् इदं हि सम्प्रदायम्
अत्र एवं विचारणीयं यत् पूर्वं किं करणीयं भवेत्, दीर्घत्वं करणीयं वा स्यात्, नुडागमो वा करणीयं वा स्यात्, किमत्र करणीयम्। उच्यते परत्वान्नुट्, परत्वात् नुडागमः पूर्वं करणीयः। नित्यं दीर्घत्वं कृतेऽपि नुटि प्राप्नोति अकृते प्राप्नोति, नित्यत्वात् दीर्घकृते ह्रस्वस्य नुडागमः न स्यात्, अतः पूर्वं नुट् एव करणीयं भवति इत्युक्तं वर्तते। एवं तर्हि आह अयं ह्रस्वान्तात् नुड् इति, ह्रस्वान्तात् अंगात् नुडागमः भवति, न च ह्रस्वान्तोऽस्ति, अत्र ह्रस्वान्तः कथं स्यात्, यदा दीर्घः स्यात् तत्र उच्यते तत्र वचनात् भविष्यति। वचनात् पूर्व तत्र तस्य भूतपूर्व ह्रस्वत्वम् आदात् नुडागमः भवितुमर्हति। वचनात् यत्र तन्नास्ति नेदं वचनात् लभ्यम् अस्ति हि एतस्य वचने प्रयोजनं किमस्ति, यत्र दीर्घत्वं प्रतिषिध्यते तिसृणां चतस्रॄणाम् इति तत्र वर्तते। उच्यते एतत् प्रयोजनं तु अत्र नास्ति, नैतदस्ति प्रयोजनम्, इह तावत् चतस्रॄणाम् अष्टचतुर्भ्यः इत्येवं रूपेण तद् दीर्घः भविष्यति। तदा उच्यते क्व तिसृणाम् इत्यत्र ग्रहणम् प्रकृतम् अनुवर्तते, नैतदस्ति प्रयोजनं तावत् चतस्रॄणां षट्चतुर्भ्यः इत्येवं भविष्यति इत्येवं पूर्वमुक्तम्। षट्चतुर्भ्यः नुडागमः स्यात् अत्र। तदा उच्यते तिसृणां त्रिग्रहणमपि प्रकृतम् अनुवर्तते। क्व प्रकृतं, त्रयस्त्रयः इत्यस्मात् त्रिग्रहणस्य अनुवृत्तिः भवति। इदं तर्हि त्वं नृणां नृपते जाय शुचिः, तो एवं रूपेण एतस्य विचारः अत्र जायते। अत्र न तावत् चतस्रॄणाम् इत्यस्य चतुर्भ्यः व्यस्य इत्येवं भविष्यति। एवं तत्र उच्यते इदं तर्हि त्वं नृणां नृपते जायसे शुचिः। अत्र कथं दीर्घः न भवति, नृणाम् इत्यत्र दीर्घः भवेत् न। उच्यते न एकम् उदाहरणं ह्रस्वग्रहणं प्रयोजयति। अत्र तु यद्यपि तस्य चरितार्थः वर्तते नृणाम् इत्यत्र, किन्तु एकम् उदाहरणं ह्रस्वग्रहणं नैकं प्रयोजयति। तत्र वचनात् भूतपूर्वगतिर्विज्ञास्यते, ह्रस्वान्तं यद्भूतपूर्वं तमुद्देश्य नुडागमः तेन तत्र दोषार्हो दीर्घकृते भवितुमर्हति। उत्तरार्थं हि सनकारग्रहणम्, सनकारग्रहणं यद् वर्तते तत्र उत्तरार्थः वर्तते। नोपधायाश्च चर्वणां, नोपधाय इति तत्र नाम इति यथा स्यात्, अर्थात् नोपधाय इति दीर्घः नाम इत्यनेनैव स्यात्, अन्यत्र न भवेत्। वर्मणां चर्वणाम् इत्यत्रापि नाम दीर्घ आमि चेत् स्यात्, कृते दीर्घे न नुट् भवेत्, वजनात् एस्तन्नासि नोपधाय चर्वणां। तो एवं एतस्यापि सूत्रस्य सम्यक्तया व्याख्यानं विहितम्। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।